शिवाय। जटाटवीकलज्ज्वलप्रवाहपावितस्थले कलेवलम्ब्य लम्बितं भुजङ्गतुङ्गमालिकं डमड्डमड्डमड्डमञ्जुनाथभट्टमर्भयं चकार चण्डताण्डवः तनोतु नः शिव शिवम्। जटाकटाह सम्भ्रम भ्रमन्निलिम्ब निर्झरी विलोल वीचिवल्लरी विराजमान मूर्धनि दगद्दगद्दगज्ज्वलल्ललाटपट्ट पावके किशोर चन्द्रशेखरे रति प्रतिक्षण मम। धराधरेन्द्र नन्दिनी विलासबन्धु बन्धुर स्फुरन्दिगन्त सप्तति प्रमोदमान मानसे कृपा कटाक्षधोरणी निरूतधरापदि वशिदिगम्बरे मनो विनोद मे वस्तुनि। जटाभुजङ्गपिङ्गलस्फुरत्फणामणिप्रभा कदम्ब कुङ्कुमद्रव प्रलिप्त दिग्वधू मुखे मदाङ्ग सिन्दुरस्फुर उत्तरीय मेधुरे मनो विनोदमद्भुतं विवर्तभूतवर्तरी। सहस्रलोचना प्रवित्त शेषलेख शेखर प्रसूनधूलिधोरणि विभूसराङ्ग्रपीठभू भुजङ्गराजमालया विवत्सजाट जूटक श्रिये चिराय जायतं चकोरबन्धसे हर। ललाट चट्टरज्जल धनञ्जय स्फुलिङ्गव निपीत पञ्चसायकं नमन् निलिम्पनायकं सुधामयोखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटा नमस्ते। कराल बाल पट्टिका जगत् जगत् जगज्जल धनञ्जयाहुति कृत प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दिनि भुजाङ्ग चित्रपत्रक प्रकल्पनैक शिल्पिनि त्रिलोचने रतिर्मम। नवीन मेघमण्डली निरुद्ध दुर्धर सुरद्भूनिषीदनीतम प्रबन्ध बन्ध कन्धर निलिम्प निर्झरी धरस्तनोति चित्त सिन्धुर कलानुदान बन्धुर श्रियं जगद्दुरन्धर। प्रफुल्ल नीलपङ्कज प्रपञ्चकालिमा प्रभा वलम्बिकण्ठकन्दलि रुचि प्रबद्ध कन्दरं स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्तकच्छिदं तमन्तकञ्चिदं भजे। अखर्व सर्वमङ्गला कला कदम्ब मञ्जरि रसप्रवाह माधुरि विजृम्भणा मधुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे। जयत्तभ्रमिक्रमद्रमद्भुजङ्गमशशोधिनिर्गमक्रमस्फुरत्कराल्बालहव्यवादिमिद्दिमिद्दिमिद्वनन्मृदङ्गतुङ्गमङ्गल पुनीक्रम प्रवत्ति प्रचण्डताण्डव शिव। त्रिसच्चित्रकल्पयो भुजङ्गमौक्तिकस्य जो गरिष्ठरत्नलोचयो सुविक्तिपक्षपक्षयो ऋणारविन्दचक्षुषो प्रजामहि महेन्द्रयो समाप्रवृत्तता सदा सदा शिवं भजाम्यहम्। कदा निलिम्ब निर्झरी निकुञ्जकोटरे वस विमुक्त दुर्मते सदा शिरस्तमञ्जलिवान् विलोल लोल लोचनो ललामपाल लग्नक शिवेति मन्त्रमुच्चरण कदा सुखी भवाम्यहम्। इदं नित्यमेव मुक्तमुक्तमुक्तमस्तवं पठन् स्मरन् बृहन्नरोगशुद्धिमेति सन्तकं हरे गुरस्य भक्तिमाश्रियाति न यथा गतिं विमोहनं हृदयहीनं सुशङ्करस्य चिन्तनम्। कैमरामैन। अवसान अरे ऐसा टाइम कैमरा का होगा क्या? गीतौ यः शम्भुपूजनपरं पठति प्रदोषे तक्षस्थिरान्त रथगजिदतुरङ्गयुक्तान् लक्ष्मी सदैव सुलक्ष्मी ददाति शम्भु। ॐ नमः शिवाय।